अप्रकृतश्लेषस्य उदाहरणम् इदानीम् उच्यते। श्लेषालङ्कारे त्रैविध्यम् उपवर्णितम् अस्माभिः। वर्ण्याश्रयः प्रकृतानेकार्थविषयकशब्दविन्यासरूपः प्रकृतः, प्रकृतश्लेषः, अप्रकृतश्लेषः, प्रकृताप्रकृतश्लेषः इति त्रैविध्यमुक्तं। तत्र प्रथमं समाप्तं। प्रथमः श्लेषः परिसमाप्तः। इदानीम् अप्रकृतश्लेषस्य उदाहरणम्। अब्जेन तन्मुखं तुल्यं हरिणाहितशक्तिना इति वर्तते। नायकः नायिकां प्रति वदति। किं वदति? अब्जेन त्वन्मुखं तुल्यम्। अब्जं नाम किं? कमलं। कमलेन त्वन्मुखं तुल्यं। तव मुखं, त्वन्मुखं हरिणाहितशक्तिना। हरिणा, हरिशब्दः सूर्ये वर्तते। अतः हरिणा सूर्येण आहितशक्तिना कृत आसक्तिना अब्जेन पद्मेन तुल्यम् इति एकः अर्थः अत्र द्योत्यते। एकः अर्थः। परन्तु अनेनैव शब्देन अन्यः अर्थः अत्र गृहीतो वर्तते। त्वन्मुखं हरिणा। हरिणा इत्यस्य हरिशब्दस्य मृगः इत्यर्थः वर्तते। मृगेण आहितशक्तिना कृतसंगेन अब्जेन, अब्जं नाम अत्र चन्द्रः, अब्जेन चन्द्रेण तुल्यम् इति द्वितीयः अर्थः। एवञ्च प्रथमार्थः अब्जेन पद्मेन तुल्यं तव मुखम् इति उक्तं। द्वितीयार्थः चन्द्रेण तुल्यम् इति उक्तं। परन्तु शब्दस्तु अत्र समानो वर्तते। तस्यैव शब्दस्य अर्थद्वयम् अस्माभिः प्रतिपादितम्। उभयोरपि पद्मचन्द्रयोः, पद्मस्यापि सर्वदा तथैव चन्द्रस्यापि अस्माभिः उपमानत्वेन वर्णनं क्रियते। अतः अप्रकृतवाक्यम्, अप्रकृतार्थबोधकवाक्यं गृहीत्वा अर्थद्वयम् अस्माभिः अत्र प्रतिपादितम्। अतः अप्रकृतश्लेषः इति उच्यते। Abja means the lotus and the moon. There are two meanings for Abja. Harinahita Saktina Atrapi Harinahita Saktina iti Samasa Shabdasya. It is also having two meanings. It expresses two meanings. Harinahita Saktina is split into two ways. Harina Ahita Saktina. Harina means Suryena Ahita Saktihi Yasya Saha Ahita Saktihi. Tena Ahita Saktina, reference to the lotus, and another meaning is Harina Hita Saktina. Harinena Arthat Murgena Ahita Saktihi Yasya Saha Harina Hita Saktihi Tena, with reference to the moon. So your face is similar to the lotus, which is attached to the sun. It is one meaning here. And your face is similar to the moon. Your face is similar to the moon, who bears the deer. Harinahita Saktina. Murgena Ahita Saktihi Kaha. Arthat Swakiya Bimbe Mrugam Stapitam. Kaha Chandraha. Ataha Harinahita Saktina Chandrena Tava Saktina Abjena Chandra Sambandina Abjena Tannakam Tulyam. Your face is similar to the moon, who bears the deer. Harinahita Saktina Abjena. Atra Abja means Kamalam iti narthaha. Abjena means Chandrena.
अपु मीन्स जलम, समुद्रे समुत्पन्नः चंद्रः, अतः अब्जेन इत्यस्य चंद्रेण इत्यर्थः. So here the poet is describing her face in two ways. So your face is similar to the moon as well as the another one, Kamala, lotus. Okay, here both the lotus and moon, both are upamanas, and hence this is an example of aprakrita shlesha. अप्रकृता इत्यस्य अर्थः कः? उपमानम् इत्यर्थः. एवञ्च सर्वदा अस्माभिः चन्द्रस्य तथा कमलस्य च उपमानत्वेन वर्णनं क्रियते. अतः अप्रकृतस्य चन्द्रस्य कमलस्य च विषये अत्र श्लेषः स्वीकृतः. अतः अप्रकृतश्लेषः इत्यर्थः. अस्यैव अपरम् उदाहरणम् इदानीम् उच्यते. नीतानाम् आकुलीभावं लुब्धैर्भूरिशिलीमुखैः सदृशे वनवृद्धानां कमलानां त्वदीक्षणे इति वर्तते. अत्रापि एवम् उच्यते. त्वदीक्षणे, तव ईक्षणे अर्थात् तव दर्शने लुब्धैः, लुब्धैः इत्यस्य अर्थः कः? मधुलोलुपैः. मधुविषये प्रीताः सन्ति भ्रमराः. अतः मधुलोलुपैः भूरिशिलीमुखैः, भूरिशिलीमुखैः, भूरिभिः शिलीमुखैः, बहुभिः शिलीमुखः. शिलीमुखं नाम किं? भ्रमरः इत्यर्थः. भूरिशिलीमुखैः बहुभिः भ्रमरैः आकुलीभावं नीतानां वने. वने मीन्स अत्र वने इत्यस्य जीवनं भुवनं वनम् इति वर्तते. वनम् इत्यस्य काननम् इत्यर्थः वर्तते. तद्वदेव वनम् इत्यस्य जलम् इत्यर्थः वर्तते. अतः वने कानने इति अन्यत्र अर्थः. अत्र वने जले वृद्धानां, वृद्धिं प्राप्तानां कमलानां पद्मानां सदृशे इति एकः अर्थः. तव ईक्षणे, तव ईक्षणे इत्यस्य अर्थः कः? ईक्षणं, ईक्षणे, ईक्षणानि. करेक्ट. ईक्षणे इत्यस्य नेत्रम् इत्यर्थः. ईक्षणे नेत्रं, नेत्रे द्विवचनम्. एवञ्च तव ईक्षणे, तव नेत्रे कथं वर्तेते इति चेत् लुब्धैः भूरिशिलीमुखैः नीतानाम् आकुलीभावं नीतानां वने वृद्धानां कमलानां सदृशे इति उक्तम् अत्र. इति एकः अर्थः. एवञ्च कमलसादृश्यं अत्र नेत्रयोः प्रदत्तं वर्तते. अतः अप्रकृतश्लेषः. कुतः अप्रकृतश्लेषः? कमलस्य सर्वदा उपमानत्वेन अस्माभिः संकीर्त्यते. अतः कमलविषये अत्र श्लेषः प्रस्तुतः वर्तते. अतः अप्रकृतश्लेषः अत्र उच्यते. अनन्तरम् अन्यः अर्थः कः इति चेत् लुब्धैः व्याधैः इत्यर्थः. लुब्धः सर्वदा लुब्धो भवति. कः? व्याधः. व्याधः मीन्स् हंटर. हंटर. व्याधैः. शिलीमुखैः इत्यस्य अर्थः कः? शिलीमुखैः नाम बाणैः. बाणैः आकुलीभावं नीतानाम्, आकुलीभावं नीतानां वने इत्यस्य इदानीम् अरण्यम् इत्यर्थः. वने अरण्ये वृद्धानां
अभिवृद्धिङ्गतानां हरिणानां सदृशे तव ईक्षणे तव नेत्रे कथं वर्तेते इत्यस्य हरिणानां वने वृद्धानां हरिणानां सदृशे हरिणानां पुनः विशेषणं कीदृशं हरिणानां विशेषणं किम् आकुलीभावं नीतानां हरिणानाम् इति विशेषणं कुतः अत्र हरिणानां कैः आकुलीभावं नीतानां कैः आकुलीभावं नीतानां बाणैः आकुलीभावं नीतानां पुनः कैः व्यादैः एवञ्च लुब्धैः व्यादैः बाणैश्च आकुलीभावं नीतानां वने वृद्धानां हरिणानां सदृशे इति पद्महरिणयोः उपमानत्वेन सर्वत्रापि अस्माभिः उपवर्ण्यते अतः उपमानत्वेन अप्रकृतत्वात् अप्रकृतविषयकः श्लेषः अत्र वर्तते आचार्य अस्मिन् श्लोके हरिणाः कुत्र अस्ति हरिणः अस्मिन् श्लोके कुत्र अस्ति हरिणानां सदृशे अत्र अरण्ये तत्र लुब्धैः नीतानाम् आकुलीभावं वनवृद्धानाम् इति वर्तते किल किन्तु कमलानां नैव वनवृद्धानां कमलानां त्वदीक्षणे इति वर्तते एकः अर्थः कलः वन इत्यस्य यदा जलम् इत्यर्थः भवति तदानीं जलवृद्धानां कमलानां नाम पद्मानाम् इत्यर्थः पुनः इदानीं पुनः वनवृद्धानाम् इत्यस्य अर्थः कः अरण्ये अभिवृद्धिं गतानां कमलानां नाम मृगाणां हरिणानाम् इत्यर्थः कुतः कमलम् इति कस्य उच्यते न केवलं कमलस्य कमलं पद्मस्य कमलम् इति नोच्यते मृगप्रभेदः वर्तते कमलम् इति तस्य नामधेयम् it is a type of deer. The name of deer is Kamala. Not particularly. It is a variety of deer. अतः तदेव तत्र लिखितं मृगप्रभेदे कमलः अत्र कमलं न कमलः तत्र कमलम् अत्र कमलः पुल्लिङ्गे कमलः एवञ्च नीतानाम् आकुलीभावं लुब्धैर्भूरिशिलीमुखैः सदृशे वनवृद्धानां कमलानां त्वदीक्षणे नीतानाम् आकुलीभावं लुब्धैर्भूरिशिलीमुखैः सदृशे वनवृद्धानां कमलानां त्वदीक्षणे अत्र आकुलीभावं नीतानाम् इति शब्दस्य पुनः उभयत्र समानः अर्थः लुब्धैः इत्यस्य अर्थद्वयं शिलीमुखैः इत्यस्य अर्थद्वयं वनवृद्धानाम् इत्यस्य अर्थद्वयं कमलानाम् इत्यस्यापि अर्थद्वयं वर्तते अतः अत्र अप्रकृत परन्तु अप्रकृतविषयक श्लेषः अत्र श्लेषः अप्रकृतविषयं स्वीकृत्य अत्र श्लेषः प्रतिपादितः श्लेषः उक्तः अतः अप्रकृतश्लेषः इति उच्यते समीचीनं वा एकवारं पठतु श्लोकं पठतु नीतानामाकुलीभावं लुब्धैर्भूरिशिलीमुखैः सदृशे वनवृद्धानां कमलानां त्वदीक्षणे कमलानां त्वदीक्षणे त्वदीक्षणे इत्यस्य उभयत्रापि समानः अर्थः तव ईक्षणं त्वदीक्षणं तव ईक्षणे त्वदीक्षणे ईक्षणम् ईक्षणे ईक्षणानि अनन्तरं प्रकृताप्रकृतश्लेषस्य इदम् उदाहरणम् इदानीं
उच्चरत् भूरि कीलालः शुशुभे वाहिनीपतिः इति वाक्यं वर्तते। अत्र प्रकृतविषयकः अप्रकृतविषयकश्च श्लेषः वर्तते, अतः प्रकृताप्रकृतविषयकश्लेषः इति उच्यते। उच्चरत् भूरि कीलालः शुशुभे वाहिनीपतिः इति वर्तते। उच्चरत् इत्यस्य किम्? उद्गच्छत् इत्यर्थः। उद्गच्छत् भूरि कीलालं। भूरि मीन्स बहु, अधिकं. कीलालं मीन्स शोणितं. कीलालं मीन्स रक्तं, ब्लड, शोणितं. ओके, अर्थद्वयं वर्तते। कीलालम् इत्यस्य जलम् इत्यपि अर्थः वर्तते, रक्तम् इत्यपि अर्थः वर्तते। अतः उद्गच्छत् भूरि कीलालं, भूरि अत्यधिकं शोणितं, यस्य सः उच्चरत् भूरि कीलालः। कः उच्चरत् भूरि कीलालः? कः उच्चरत्? उद्गच्छत् भूरि, उद्गच्छत् भूरि च तत् कीलालञ्च भूरि कीलालं। विग्रहवाक्यं कथं? भूरि च तत् कीलालञ्च भूरि कीलालं। उच्चरत् भूरि कीलालं यस्य सः उच्चरत् भूरि कीलालः इति बहुव्रीहि समासः। उच्चरत् भूरि कीलालः कः? वाहिनीपतिः। वाहिनीपतिः इत्यस्य अर्थः कः? वाहिनीपति मीन्स कमांडर। वाहिनीपतिः नाम सेनापतिः इत्यर्थः। सेनायाः पतिः, सेनापतिः। सः शुशुभे इति प्राकरणिकः अर्थः। कश्चन सेनापतिः आसीत्, तस्य पुनः किम् अभूत्? युद्धानन्तरं तस्य शरीरात् रक्तं पुनः पुनः उद्गच्छदासीत्, बहिः उद्गच्छदासीत्। किं? रक्तं, शोणितम्। अतः सः कीदृशः सेनापतिः? उच्चरत् भूरि कीलालः सः सेनापतिः शुशुभे। शुशुभे मीन्स he shines, शोभां प्राप्तवान् इत्यर्थः। अनन्तरम् अन्यः अर्थः कः? उच्चरत् भू, इदं तु प्राकरणिकः अर्थः। युद्धसन्दर्भे सेनापतिं स्वीकृत्य अस्माभिः वर्णनं कृतम्, अतः अयं प्रकृतः भवति सेनापतिः, अतः प्रकृतार्थः उक्तः। अप्रकृतार्थे उच्चरत् भूरि कीलालम्, उच्चरत् उद्गच्छत्, भूरि अत्यधिकं, कीलालं नाम जलं, यस्य सः उच्चरत् भूरि कीलालः। वाहिनीपतिः इत्यस्य अर्थः कः? वाहिनीनां, नदीनां इत्यस्य। वाहिनी मीन्स वहति इति वाहिनी, अतः वाहिनीनां नदीनां पतिः। कः नदीनां पतिः? समुद्रः। समुद्रः शुशुभे, शोभां प्राप्तवान् समुद्रः इति अप्राकरणिकः अर्थः उच्यते, अप्रस्तुतः अर्थः उच्यते। अतः अत्र एकः अर्थः प्रकृतविषयकः, अपरः अर्थः अप्रकृतविषयकः, एवञ्च प्रकृताप्रकृतविषयकः श्लेषः भवति। पूर्वं किम् अभूत्? कमलविषयकः, तत्र चन्द्रविषयकः, उभयोरपि अप्रकृतत्वात् अप्रकृत उपमा अप्रकृतः, अप्रकृतार्थः कः? उपमानम्। उपमानविषयकः श्लेषः तत्र उक्तः, परन्तु अत्र एकः अर्थः उपमेयसम्बद्धः, अपरः अर्थः उपमानसम्बद्धो वर्तते। अतः प्रकृताप्रकृतविषयकश्लेषः इति उच्यते। Kilala means here there are two meanings of kilala. Two meanings for kilala, that is, one is blood and another one is water. So Vahinipati means two meanings. Vahinipati Samudraha ityartha, and a commander of the army and the ocean. So the commander of the army shone, he shone with blood flowing profusely is the meaning
in the context, Prakritarthaha, the ocean shone with the water waves rising high. No, is the other meaning which is non-relevant, aprakrita shlesaha. Acharya, एकः प्रश्नः 1 अस्मिन् minute. श्लोके Battery is running low. Why I don't know. अस्मिन् 1 second. श्लोके समुद्रः उपमानः सेनापतिः उपमेयः वा? Yeah, 1 minute. इदानीं वदतु. अस्मिन् श्लोके समुद्रः उपमानः and समुद्रः उपमानं. सेनापतिः उपमेयः. सेनापतिः उपमेयः. उत्तमम्. ज्ञातं वा? आम्, ज्ञातम्. यदि समुद्रस्यैव वर्णनं क्रियते तर्हि समुद्रः उपमेयः भवति, अन्यत् उपमानं भवति, सेनापतिः तदानीम् उपमानं भवति, तथापि वक्तुं शक्यते. So the ocean shone with the water waves rising high is another meaning, which is non-relevant. So aprakrita shlesha, prakrita vijayakaha shlesha. Since the words convey a relevant and a non-relevant meaning, this is an example of prakrita shlesha. Similarity between the prakrita and aprakrita is suggested here. सादृश्यमपि अत्र वर्णितं वर्तते. अतः प्रकृताप्रकृतश्लेषः इति उच्यते. अस्यैव अपरम् उदाहरणम् इदानीम्. असा उदयमारूढः कान्तिमान् रक्तमण्डलः राजा हरति लोकस्य हृदयं मृदुलैः करैः. समीचीनं वर्तते. अत्र किम् उच्यते? असौ उदयमारूढः कान्तिमान् रक्तमण्डलः कः राजा लोकस्य हृदयं मृदुलैः करैः हरति इति वर्तते. अत्र उदयमारूढः, उदयं नाम अभिवृद्धिं प्राप्तः कः? रक्तमण्डलः. रक्तमण्डलः नाम रक्त इत्यस्य अनुरक्त इत्यर्थः. उदयम् अर्थात् अभिवृद्धिं गतः कश्चन राजा आसीत्. स तु राजा इदानीम् अभिवृद्धिं गतः. एवञ्च अभिवृद्धिं गतः प्राप्तः कः? रक्तमण्डलः. रक्तमण्डलः नाम अनुरक्तप्रजः. अनुरक्तप्रजः ಅಂದರೆ प्रजाः राज्ञी अनुरक्ताः. अतः सः राजा अनुरक्तप्रजः. राजा अयं राजा इत्यस्य राजा नृपतिः भूपतिः इत्येव अर्थः. अभिवृद्धिं गतः कश्चन राजा सः अनुरक्तप्रजः वर्तते. अनुरक्ताः प्रजाः यस्मिन् सः अनुरक्तप्रजः. सः नृपतिः मृदुलैः करैः इत्यस्य अल्पैः ग्राह्यधनैः लोकहृदयं हरति. ज्ञातं वा? अत्र कर शब्दस्य अर्थद्वयम्. कर मीन्स् hand and another one is tax. राजा किं करोति इदानीं? मृदुलैः करैः इत्यस्य अत्यल्पैः by the little bit of tax. मृदुलैः करैः ग्राह्यधनैः अल्पैः ग्राह्यधनैः लोकहृदयं हरति. लोकस्य जनस्य हृदयम् आहरति आवर्जयति इति प्राकरणिकः अर्थः, प्रकृतार्थः. ज्ञातं वा? त्वया न चिन्तितं? एवम्. अनन्तरम् अन्यः अर्थः कः? अप्रकृतार्थः कः? उदयमारूढः इत्यस्य उदयङ्गतः आकाशे पूर्वदिशि उदयङ्गतः रक्तमण्डलः इत्यस्य शोणितमण्डलः
अरुणमण्डलः कः राजा इत्यस्य चन्द्रः रात्रौ राजा चन्द्रः मृदुकिरणैः मृदुलैः करैः इत्यस्य मृदुकिरणैः जनहृदयम् आकर्षति जनानां हृदयम् आकर्षति इति चन्द्रविषयकः अर्थः अत्र प्रतिपादितः एवञ्च एकः अर्थः राजविषयकः राजविषयकः अर्थः अत्र प्रस्तुतः चन्द्रविषयकः अर्थः अप्रस्तुतः एवञ्च प्रकृतार्थस्य अप्रकृतार्थस्य प्रतिपादने अत्र श्लेषः स्वीकृतः एवञ्च श्लेषः कुतः स्वीकृतः प्रकृतार्थस्यापि वर्णनं भवेत् अप्रकृतार्थस्यापि वर्णनम् इति दृष्ट्या अत्र श्लेषः स्वीकृतः अतः अयं श्लेषः प्रकृताप्रकृतश्लेषः पूर्वमपि तथैव अभूत् प्रकृतार्थस्य वर्णनार्थं प्रकृतार्थः कः पूर्वं सेनापतिः अप्रकृतार्थः कः समुद्रः एवञ्च प्रकृतार्थस्य अप्रकृतार्थस्य च बोधनार्थं प्रतिपादनार्थं श्लेषः आदृतः अतः प्रकृताप्रकृतश्लेषः इति पूर्वस्मिन् उदाहरणे वक्तव्यम् अतः प्रकृताप्रकृतश्लेषस्य उदाहरणम् इदानीम् उदाहरणं समाप्तम् असाबुदयमारूढः कान्तिमान् रक्तमण्डलः राजा हरति लोकस्य हृदयं मृदुलैः करैः समीचीनं वर्तते इदमत्र अवधेयम् इदानीम् अयं विशेषो वर्तते उदाहरणत्रये अयं विशेषो वर्तते इदानीं प्रथमोदाहरणं किम् सर्वदा अत्रापि विशेषः वर्तते सर्वदो माधवः पायात् सयो गङ्गाम् अदीदरत् इत्यत्र हरिणाहितशक्तिना इत्यत्र च परस्परविलक्षणं पदभङ्गम् अपेक्ष्य नानार्थबोधनात् सभङ्गश्लेषः सर्वदो माधवः पायात् इत्यत्र एकस्य अर्थस्य वर्णनार्थं सर्वदः माधवः इति पदच्छेदः कृतः शिवः इति अर्थस्य प्रतिपादनार्थं सर्वदा उमाधवः इति पदस्य भङ्गः अस्माभिः कृतः एवञ्च सयो गङ्गाम् अदीदरतु इत्यत्र अगं गाम् अदीदरत् सयो गङ्गाम् अदीदरतु इति शब्दस्य भङ्गं कृत्वा श्लेषार्थः तत्र कथितः अतः सः श्लेषः सभङ्गश्लेषः इति उच्यते पदानां द्विधा भङ्गं विधाय अर्थद्वयं प्रतिपादितम् एवं किल शब्दानां भङ्गं विभिन्नरूपेण भङ्गं कृत्वा अर्थद्वयम् अस्माभिः प्रतिपादितं तत्र अनन्तरम् अब्ज इति वर्तते कीलालपद वर्तते वाहिनीपतिः इति वर्तते एतेषु पदेषु पुनः अस्माभिः पदभङ्गं न कृतं पदानां भङ्गं न कृतं परन्तु अब्जपदस्य अर्थद्वयं वर्तते कीलालपदस्य वाहिनीपदस्य च अर्थद्वयमेव वर्तते एवञ्च पदभङ्गम् अनपेक्ष्य अस्माभिः नानार्थबोधनात् अभङ्गश्लेषः एवञ्च सभङ्गश्लेषः अभङ्गश्लेषः इति प्रकारान्तरेण अपि श्लेषस्य द्वैविध्यम् अस्माभिः उपवर्णितुं शक्यते पद्मावती ज्ञातं वा आम् आचार्य यदा द्विविधः श्लेषे भङ्गः भवति इदानीं श्लेषे द्वैविध्यं वर्तते सभङ्गश्लेषः एकः अभङ्गश्लेषः एकः पदानां द्विधा भङ्गं विधाय अर्थद्वयस्य उपवर्णनं भङ्गम् अनपेक्षैव अर्थद्वयस्य उदाहरणं तदानीम् अभङ्गश्लेषः भवति
एवञ्च प्रकृताप्रकृतश्लेषे अप्रकृतार्थस्य यद्यपि व्यङ्ग्यत्वं केषाञ्चिन्मतम् अप्रकृतार्थः शब्देन बोधितः भवेत् इति न व्यङ्ग्यः यदि भवति तदापि अभङ्गश्लेषः अप्रकृताप्रकृतश्लेषे व्यङ्ग्य अप्रकृतार्थस्य व्यङ्ग्यत्वं स्वीकृत्यापि तत्र अस्माभिः श्लेषः इति वक्तुं शक्यते अन्ये तु तस्यापि वाच्यत्वम् अङ्गीकृत्य प्रकृताप्रकृतयोः अभेदः सादृश्यं वा व्यङ्ग्यम् इति वदन्ति अन्ये पुनः किं वदन्ति अप्रकृतार्थस्यापि वाच्यत्वमेव स्वीकृत्य प्रकृताप्रकृतयोः सादृश्यं पुनः व्यङ्ग्यं भवति इति उच्यते अत्र प्रथममते प्रकृताप्रकृतश्लेषः न उदाहर्तव्यः द्वितीयमते शब्दशक्तिमूल वस्तुध्वनिः न उदाहर्तव्यः इति उच्यते ज्ञातं वा नैव ज्ञातं वदतु ज्ञातम् आचार्य वदतु वदतु किं ज्ञातम् इति वदतु श्लेषाः in one side there are 3 types of shlesha. No, Prakrita only the last para I want the last okay para. There are 2 kinds one. of shlesha. 2 kinds of shlesha. No, that's also completed. Yes, sabanga shleshah avanga shleshah. Yes, that's good. Anantaram yaduktam maya tat prakrita prakrita shleshe aprakritaarthasya व्यङ्ग्यत्वम् इति केषाञ्चिन् मतम् no, этот not ज्ञातम् आचार्य. Этот not ज्ञातम्. अतः तदानीम् अलङ्कारशास्त्रस्य आवश्यकता भवति ज्ञातं वा एतत् कृपया आङ्ग्लभाषायां वदतु भवान्. Can you please repeat last one point in English? प्रकृताप्रकृतश्लेषे अप्रकृतार्थस्य व्यङ्ग्यत्वमिति केषाञ्चिन् मतम् अन्ये तु तस्यापि वाच्यत्वम् अङ्गीकृत्य प्रकृताप्रकृतयोः अभेदः सादृश्यं वा व्यङ्ग्यम् इति वदन्ति अत्र प्रथममते प्रकृताप्रकृतश्लेषः नोदाहर्तव्यः द्वितीयमते शब्दशक्तिमूलध्वनिः न उदाहर्तव्यः ज्ञातं वा तत् एतत् न ज्ञातम्. नैव प्रकृताप्रकृतश्लेषे किं भवति अत्र एवमुच्यते प्रकृताप्रकृतश्लेषे शब्दस्तु पुनः एक एव भवति शब्दस्य पुनः सभङ्गं वा अभङ्गं वा कृत्वा यदि अर्थद्वयः वर्ण्यते अर्थद्वयस्य प्रतिपादनं क्रियते शब्दशः एव तदानीं प्रकृताप्रकृतश्लेषः भवति प्रकृतार्थस्य अप्रकृतार्थस्य ज्ञातं वा न ज्ञातं नैव ज्ञातम् इदानीं किमुच्यते इत्यस्य इदानीमेव किञ्चिदुच्यते गङ्गायां घोषः इति वर्तते किं वदतु गङ्गायां घोषः घोषः इत्यस्य ग्रामः इत्यर्थः आभीरपल्ली ओके पल्ली मीन्स ग्राम
village, a tiny village. Mhm. Gangayam Ghoshaha. Ghoshaha means a tiny village. Mhm. Is it possible a grama which is in Ganga? It is Ganga, Gangaya no, it Katire. is in Ganga Pravaha. Gangayam means Ganga Jale. Ganga Jale gramaha bhavati va? न Naiva. भवति. नैव. अतः गङ्गायाम् इत्यस्य गङ्गा प्रवाहः इति अर्थः. Mhm. घोषः इत्यस्य ग्रामः इत्यर्थः. ज्ञातं वा? Mhm. अत्र अस्माभिः किम् उच्यते, यः कोऽपि शब्दः यङ्कमपि अर्थं बोधयितुं मध्ये कश्चन व्यापारः आवश्यकः. Vyaparah इदानीं nama? तदेव व्यापारः नाम वृत्तिः. वृत्तिः वृत्तिः व्यापारः इति उच्यते. वृत्तिः नाम इदानीं अत्र पुस्तकं वर्तते इति अहं वदामि. पुस्तकम् इति शब्दस्य कः अर्थः? पुस्तकं, बुक् इत्यर्थः. ओके. एवञ्च पुस्तकम् इति शब्दः पुस्तकरूपम् अर्थं बोधयति. इट् गिव्स् द मीनिङ्ग् आफ् बुक्. ओके. परन्तु यः कोऽपि शब्दः पुस्तकम् इति शब्दः पुस्तकरूपम् अर्थं बोधयितुं मध्ये कश्चन व्यापारः वर्तते. व्यापारः नाम वृत्तिः. नाम तत्र शक्ति इत्याख्या वृत्तिः अङ्गीकृता. अतः किं भवति? एवञ्च एवम् उच्यते. पुस्तकम् इति शब्दः शक्तिवृत्त्या, शक्ति इति व्यापारं स्वीकृत्य पुस्तकम् इत्यर्थं बोधयति. ज्ञातं वा? शक्ति, शक्तिः इति वृत्तिः, वृत्तेः नामधेयं शक्तिवृत्तिः इति उच्यते. शक्तिवृत्तिः इत्यस्य एवञ्च पुस्तकम् इति अर्थः शक्यार्थः. शक्तिवृत्त्या बोधितः अर्थः शक्यार्थः. शक्तिवृत्त्या पुस्तकम् इति अर्थं कः बोधयति? पुस्तकम् इति पदं. ज्ञातं वा? अतः पुस्तकम् इति पदं शक्तम् इति उच्यते. इदानीं चिन्तयतु पुनः. पद्मावती का भवति? पद्मावती इति कश्चन शब्दः. ज्ञातं वा? पद्मावतीम् आनय इति अहं वदामि. झटिति सः अन्यः तमालः किं करोति? भवतीम् आनयति. एवञ्च पद्मावती इति शब्दस्य तमालस्य माता. पद्मावती शब्दस्य कः अर्थः? तमालस्य माता पद्मावती इति काचित् व्यक्तिः, काचित् व्यक्तिः, मनुष्यः, काचित् व्यक्तिः अर्थः. एवं किल? तद्मास्तु. एतत् पश्यतु. इदानीं पुस्तकम् इति वर्तते. अहं वदामि पुस्तकं पठामि. अत्र पुस्तकम् इति शब्दः. अर्थः कः? एतत् पुस्तकं. दिस् इस् ओके. सो पुस्तकम् इति शब्दः पुस्तकरूपो अर्थः. एवञ्च शब्दः एतदर्थं प्रतिपादयितुं मध्ये in between of this artha and this shabda there is some sambandha that is called shakti vyapara. So this pustakam iti shabdaha pustakam rupam artham katam bodhayati? Shakti vyaparena bodhayati. शक्ति व्यापारेण बोधयति. अतः अयम् अर्थः शक्यार्थः. इदं पदं पुस्तकम् इति पदं शक्तम्. Okay. Okay. You see why I am telling you
Please see the book. Then what will you do? What are you doing? Pustakam pashyatu. Tadanim kiं karoti bhavati? Pustakam pashyami. Pashyati. Katham? Katham netrena. Why you are not seeing pen? Because pustakam iti shabdasya pustakam arthaha. Arthaha. Who told? Who told you that pustakam means this one? Who told you to this one? My mother. Not only for you, everybody is recognizing that pustakam means this one. How it is possible? Because Ishvara Sanketaha, Ishvara Ichcha evam vartate. Pustakam iti shabdena pustaka rupo arthaha bodhayatu. Pustaka rupam arthayatu pustakam iti shabdaha. Iti Ishvara Ichcha vartate. Sa Ishvara Ichcha eva Shaktihi. Anantaram punaha anyasmin dine etat sarvam vadami. Etadeva shabdakande ayameva pataha. Gnatam va? Anumanakandena pratyakshakandah anumanakandah shabdakandah iti vartate. Shabdakande ayameva pataha. Vistrutam vartate. Etad adhikritya eva etavanti pustakani virajante. Bahuni pustakani vartate. अतः शास्त्रं पुनः अत्यगाधं वर्तते, अपारं वर्तते शास्त्रम्. अतः मया किमुच्यते वदतु? हरये नमः इति उच्यते.